वेद आगतनवान् भवति अग्निर्वा अपामागतनम् आगतनवान् भवति यो अग्नेरागतनं वेद आगतनवान् भवति आपो वा अग्नेरागतनम् आगतनवान् भवति य एवं वेद योपामागतनं वेद आगतनवान् भवति वायुर्वा अपामागतनम् आगतनवान् भवति यो वायोरागतनं वेद आगतनवान् भवति आपो वै वायोरागतनम् आगतनवान् भवति य एवं वेद योपामागतनं वेद आगतनवान् भवति असौ वै तपन्नपामागतनम् आगतनवान् भवति यो मुष्यतपत आगतनं वेद आगतनवान् भवति आपो वा अमुष्यतपत आगतनम् आगतनवान् भवति य एवं वेद योपामागतनं वेद आगतनवान् भवति चन्द्रमा वा अपामागतनम् आगतनवान् भवति यः चन्द्रमस आगतनं वेद आगतनवान् भवति आपो वै चन्द्रमस आगतनम् आगतनवान् भवति य एवं वेद योपामागतनं वेद आगतनवान् भवति नक्षत्राणि वा अपामागतनम् आगतनवान् भवति यो नक्षत्राणामागतनं वेद आगतनवान् भवति यापो वै नक्षत्राणामागतनम् आगतनवान् भवति य एवं वेद योपामागतनं वेद आगतनवान् भवति पर्जन्यो वा अपामागतनम् आगतनवान् भवति यः पर्जन्यस्यागतनं वेद आगतनवान् भवति यापो वै पर्जन्यस्यागतनम् आगतनवान् भवति य एवं वेद योपामागतनं वेद आगतनवान् भवति संवत्सरो वा अपामागतनम् आगतनवान् भवति यः संवत्सरस्यागतनं वेद आगतनवान् भवति आपो वै संवत्सरस्यागतनम् आगतनवान् भवति य एवं वेद यो अप्सुनामन्ततिष्ठितां वेद प्रत्येव तिष्ठति वो ॐ तद्ब्रह्मा वो ॐ तद्वायुः वो ॐ तदात्मा वो ॐ तत्सत्यं वो ॐ तत्सर्वं वो ॐ तत्पुरोर्नमः अन्तश्चरति भूतेषु गुहायां विश्वमूर्तिषु संयज्ञस्त्वं वषट्कारस्त्वमिन्द्रस्त्वं विष्णुस्त्वं रुद्रस्त्वं ब्रह्मत्वं प्रजापतिः त्वं तथा आपो ज्योतिरसामृतं ब्रह्मभूत्वस्य परो यद्भूमेः क्रूरं तदितो हरामि पराचीं निरृतिं निर्वाहयामि इदग्श्रेकः अवसानमागन्म देवागोमति अश्वावति इदमस्तु प्रभूम श्योना पृथिवी भवान् रक्षरा निवेशनी यच्छानशर्म सप्रताः इहेव तिष्ठ निमिता किल्वलास्यादिरावति मध्ये काल्प्यस्तिष्ठान्मात्ता प्रापन्नघायवः आत्मा कुमारः तरुणः आवत्सः जगतासः आत्मा परिश्रुतः कुम्भाः आदत्तः करशीरगन्ने वास्तो ओष्पदे प्रतिजानी यस्मान् स्वावेशो अनमीवो भवाः यत्ते महे प्रतिदन्नोषस्वसन्नगे विद्युपते सञ्चतुष्पदे वास्तो ओष्पदे शक्मया सकंसता ते शक्षीमहिरण्डगा गातुमत्या आवह क्षेमवतयो केवरन्नो यूजम्पादस्वस्तिभिस्वदानः वास्तो ओष्पदे प्रतरणो नगे दिगोभिरश्वे बिरिन्दो अचरासस्ते शक्येष्कामपटेम पुत्राणपतिनो जुषस्व अमीवः वास्तो ओष्पदे विश्वारूपान्या विसन् सखा सुसेवगैरिनः शिवगं शिवं सुलभ वास्तुपुरुषाय विद्महे भूमिपुत्राय धीमहि तन्नः वास्तुः प्रचोदयात् आराधित समस्त देवताभ्यः नमो नमः वेदोक्त मंत्र पुष्पाणि समर्पयामि सर